ओम श्री गणेशाय नमः। ओम देवी स्कंदमातायै नमः। सिंहासनगता नित्यं पदमाञ्चितकरद्वया शुभदास्तु सदा देवी स्कंदमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कंदमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा चतुर्भुजा स्कन्दमाता यशस्विनीं। धवलवर्णा विशुद्धचक्रस्थितौ पञ्चमदुर्गा त्रिनेत्राम् अभयपदमयुग्मकरां दक्षिण उरुपुत्रधरां भजे। पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलधारिणीं। प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां चारुत्रिवले नितम्बनीं। नमामि स्कन्दमाता स्कन्दधारिणीं समग्रतत्त्वसागरं पारपारगहरां। शिवा प्रभा समुज्ज्वलां स्फुपच्छशागशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तिभास्करां। महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दितां यथार्थनिर्मलाद्भुतां। अतर्क्यरोचिरुविजां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमोचितां। नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रजां सुशुद्धतत्त्वतोषणां त्रिवेदमारभूषणां। सुधार्मिकोपकारिणी सुरेन्द्रवैरिघातिनीं शुभां पुष्पमालिनीं सुवर्णकल्पशाखिनीं। तमोन्धकारयामिनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनज्जयोग्रकारिकां। सुशुद्धकालकन्दला सुबृड्बृन्दमज्जुलां प्रजायिनी प्रजावती नमामि मातरं सतीं। स्वकर्मकारणे गतिं हरिप्रया च पार्वतीं अनन्तशक्तिकान्तिदां यशोऽर्थभुक्तिमुक्तिदां। पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां। जयेश्वरी त्रिलोचने प्रसीद देवि पाहि माम्। ऐं बीजालिङ्का देवी पदयुग्मधरा परा हृदयं पातु सा देवी कार्तिकेययुतां। श्रीह्रीं हुं ऐं देवी परवस्या पातु सर्वदा। सर्वाङ्गमे सदा पातु स्कन्दमाता पुत्रप्रदां। वाणवाणामृते हुं फट् बीजसमन्वितां। उत्तरस्या तथाग्ने च वारुणे नैऋतेवतु। इन्द्राणी भैरवी चैव सिताङ्गी च संहारिणी। सर्वदा पातु मां देवी चान्यान्यासु हि दिक्षु वै। सिंहासनगता नित्यं पदमाञ्चितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा चतुर्भुजा स्कन्दमाता यशस्विनीं। धवलवर्णा विशुद्धचक्रस्थितौ पञ्चमदुर्गा त्रिनेत्राम् अभयपदमयुग्मकरां दक्षिण उरुपुत्रधरां भजे। पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलधारिणीं।
प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां चारुत्रिवलिनितम्बनीं नमामि स्कन्दमाता स्कन्दधारिणीं समग्रतत्त्वसागरं पारपारगहरां शिवा प्रभा समुज्ज्वलां स्फुपच्छशागशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तिभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दितां यथार्थनिर्मलाद्भुताम् अतर्क्यरोचिरुविजां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमोचितां नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रजां सुशुद्धतत्त्वतोषणां त्रिवेदमारभूषणां सुधार्मिकोपकारिणी सुरेन्द्रवैरिघातिनीं शुभां पुष्पमालिनीं सुवर्णकल्पशाखिनीं तमोन्धकारयामिनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनज्जयोग्रकारिकां सुशुद्धकालकन्दला सुबृड्बृन्दमज्जुलां प्रजायिनी प्रजावती नमामि मातरं सतीं स्वकर्मकारणे गतिं हरिप्रया च पार्वतीं अनन्तशक्तिकान्तिदां यशोऽर्थभुक्तिमुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां जयेश्वरी त्रिलोचने प्रसीद देवि पाहि माम् ऐं बीजालिङ्का देवी पदयुग्मधरा परा हृदयं पातु सा देवी कार्तिकेययुतां श्रीह्रीं हुं ऐं देवी परवस्या पातु सर्वदा सर्वाङ्गमे सदा पातु स्कन्दमाता पुत्रप्रदां वाणवाणामृते हुं फट् बीजसमन्वितां उत्तरस्या तथाग्ने च वारुणे नैऋतेवतु इन्द्राणी भैरवी चैव सिताङ्गी च संहारिणी सर्वदा पातु मां देवी चान्यान्यासु हि दिक्षु वै सिंहासनगता नित्यं पदमाञ्चितकरद्वयां शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता नमस्तस्यै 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 नमो नमः वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा चतुर्भुजा स्कन्दमाता यशस्विनीं धवलवर्णा विशुद्धचक्रस्थितो पञ्चमदुर्गा त्रिनेत्राम् अभयपदमयुगमकरां दक्षिण उरुपुत्रधरां भजे पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयोरकिङ्किणी रत्नकुण्डलधारिणीं प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां चारुत्रिवलिनितम्बनीं नमामि स्कन्दमाता स्कन्दधारिणीं समग्रतत्त्वसागरं पारपारगहरां शिवा प्रभा समुज्ज्वलां स्फुपच्छशागशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तिभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दितां यथार्थनिर्मलाद्भुताम् अतर्क्यरोचिरुविजां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमोचितां नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रजां सुशुद्धतत्त्वतोषणां त्रिवेदमारभूषणां सुधार्मिकोपकारिणी सुरेन्द्रवैरिघातिनीं
शुभां पुष्पमालिनीं सुवर्णकल्पशाखिनीं तमोन्धकारयामिनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनज्जयोग्रकारिकां सुशुद्धकालकन्दला सुबृड्बृन्दमज्जुलां प्रजायिनी प्रजावती नमामि मातरं सतीं स्वकर्मकारणे गतिं हरिप्रया च पार्वतीं अनन्तशक्तिकान्तिदां यशोऽर्थभुक्तिमुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां जयेश्वरी त्रिलोचने प्रसीद देवि पाहि माम् ऐं बीजालिङ्का देवी पदयुग्मधरा परा हृदयं पातु सा देवी कार्तिकेययुतां श्रीह्रीं हुं ऐं देवी परवस्या पातु सर्वदा सर्वाङ्गमे सदा पातु स्कन्दमाता पुत्रप्रदां वाणवाणामृते हुं फट् बीजसमन्वितां उत्तरस्या तथाग्ने च वारुणे नैऋतेवतु इन्द्राणी भैरवी चैव सिताङ्गे च संहारिणी सर्वदा पातु मां देवी चान्यान्यासु हि दिक्षु वै सिंहासनगता नित्यं पदमाञ्चितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता नमस्तस्यै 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 नमो नमः वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा चतुर्भुजा स्कन्दमाता यशस्विनीं धवलवर्णा विशुद्धचक्रस्थितौ पञ्चमदुर्गा त्रिनेत्राम् अभयपदमयुग्मकरां दक्षिण उरुपुत्रधरां भजे पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयोरकिङ्किणी रत्नकुण्डलधारिणीं प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां चारुत्रिवले नितम्बनीं नमामि स्कन्दमाता स्कन्दधारिणीं समग्रतत्त्वसागरं पारपारगहरां शिवा प्रभा समुज्ज्वलां स्फुपच्छशागशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तिभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दितां यथार्थनिर्मलाद्भुतां अतर्क्यरोचिरुविजां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमोचितां नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रजां सुशुद्धतत्त्वतोषणां त्रिवेदमारभूषणां सुधार्मिकोपकारिणी सुरेन्द्रवैरिघातिनीं शुभां पुष्पमालिनीं सुवर्णकल्पशाखिनीं तमोन्धकारयामिनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनज्जयोग्रकारिकां सुशुद्धकालकन्दला सुबृड्बृन्दमज्जुलां प्रजायिनी प्रजावती नमामि मातरं सतीं स्वकर्मकारणे गतिं हरिप्रया च पार्वतीं अनन्तशक्तिकान्तिदां यशोऽर्थभुक्तिमुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां जयेश्वरी त्रिलोचने प्रसीद देवि पाहि माम् ऐं बीजालिङ्का देवी पदयुग्मधरा परा हृदयं पातु सा देवी कार्तिकेययुतां श्रीह्रीं हुं ऐं देवी परवस्या पातु सर्वदा सर्वाङ्गमे सदा पातु स्कन्दमाता पुत्रप्रदां वाणवाणामृते हुं फट् बीजसमन्वितां
उत्तरस्या तथाग्ने च वारुणे नैरृतेवतु इन्द्राणी भैरवी चैव सिताङ्गी च संहारिणी सर्वदा पातु मां देवी चान्यान्यासु हि दिक्षु वै सिंहासनगता नित्यं पदमाञ्चितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता नमस्तस्यै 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 नमो नमः वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा चतुर्भुजा स्कन्दमाता यशस्विनीं धवलवर्णा विशुद्धचक्रस्थितौ पञ्चमदुर्गा त्रिनेत्राम् अभयपदमयुग्मकरां दक्षिण उरुपुत्रधरां भजे पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयोरकिङ्किणी रत्नकुण्डलधारिणीं प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां चारुत्रिवलिनितम्बनीं नमामि स्कन्दमाता स्कन्दधारिणीं समग्रतत्त्वसागरं पारपारगहरां शिवा प्रभा समुज्ज्वलां स्फुपच्छशागशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तिभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दितां यथार्थनिर्मलाद्भुताम् अतर्क्यरोचिरुविजां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमोचितां नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रजां सुशुद्धतत्त्वतोषणां त्रिवेदमारभूषणां सुधार्मिकोपकारिणी सुरेन्द्रवैरिघातिनीं शुभां पुष्पमालिनीं सुवर्णकल्पशाखिनीं तमोन्धकारयामिनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनज्जयोग्रकारिकां सुशुद्धकालकन्दला सुबृड्बृन्दमज्जुलां प्रजायिनी प्रजावती नमामि मातरं सतीं स्वकर्मकारणे गतिं हरिप्रया च पार्वतीं अनन्तशक्तिकान्तिदां यशोऽर्थभुक्तिमुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां जयेश्वरी त्रिलोचने प्रसीद देवि पाहि माम् ऐं बीजालिङ्का देवी पदयुग्मधरा परा हृदयं पातु सा देवी कार्तिकेययुतां श्रीह्रीं हुं ऐं देवी परवस्या पातु सर्वदा सर्वाङ्गमे सदा पातु स्कन्दमाता पुत्रप्रदां वाणवाणामृते हुं फट् बीजसमन्वितां उत्तरस्या तथाग्ने च वारुणे नैरृतेवतु इन्द्राणी भैरवी चैव सिताङ्गी च संहारिणी सर्वदा पातु मां देवी चान्यान्यासु हि दिक्षु वै सिंहासनगता नित्यं पदमाञ्चितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता नमस्तस्यै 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 नमो नमः वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा चतुर्भुजा स्कन्दमाता यशस्विनीं धवलवर्णा विशुद्धचक्रस्थितौ पञ्चमदुर्गा त्रिनेत्राम् अभयपदमयुग्मकरां दक्षिण उरुपुत्रधरां भजे पटाम्बरपरिधानां मृदुहास्या
नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलधारिणीं प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां चारुत्रिवलिनितम्बनीं नमामि स्कन्दमातां स्कन्दधारिणीं समग्रतत्त्वसागरं पारपारगहरां शिवा प्रभा समुज्ज्वलां स्फुपच्छशागशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तिभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दितां यथार्थनिर्मलाद्भुतां अतर्क्यरोचिरुविजां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमोचितां नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रजां सुशुद्धतत्त्वतोषणां त्रिवेदमारभूषणां सुधार्मिकोपकारिणी सुरेन्द्रवैरिघातिनीं शुभां पुष्पमालिनीं सुवर्णकल्पशाखिनीं तमोन्धकारयामिनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनज्जयोग्रकारिकां सुशुद्धकालकन्दला सुबृड्बृन्दमज्जुलां प्रजायिनी प्रजावती नमामि मातरं सतीं स्वकर्मकारणे गतिं हरिप्रया च पार्वतीं अनन्तशक्तिकान्तिदां यशोऽर्थभुक्तिमुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां जयेश्वरी त्रिलोचने प्रसीद देवि पाहि माम् ऐं बीजालिङ्का देवी पदयुग्मधरा परा हृदयं पातु सा देवी कार्तिकेययुतां श्रीह्रीं हुं ऐं देवी परवस्या पातु सर्वदा सर्वाङ्गमे सदा पातु स्कन्दमाता पुत्रप्रदां वाणवाणामृते हुं फट् बीजसमन्वितां उत्तरस्या तथाग्ने च वारुणे नैऋतेवतु इन्द्राणी भैरवी चैव सिताङ्गी च संहारिणी सर्वदा पातु मां देवी चान्यान्यासु हि दिक्षु वै सिंहासनगता नित्यं पदमाञ्चितकरद्वयां शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता नमस्तस्यै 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 नमो नमः वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा चतुर्भुजा स्कन्दमाता यशस्विनीं धवलवर्णा विशुद्धचक्रस्थितौ पञ्चमदुर्गा त्रिनेत्राम् अभयपदमयुग्मकरां दक्षिण उरुपुत्रधरां भजे पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलधारिणीं प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां चारुत्रिवलिनितम्बनीं नमामि स्कन्दमातां स्कन्दधारिणीं समग्रतत्त्वसागरं पारपारगहरां शिवा प्रभा समुज्ज्वलां स्फुपच्छशागशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तिभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दितां यथार्थनिर्मलाद्भुतां अतर्क्यरोचिरुविजां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमोचितां नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रजां सुशुद्धतत्त्वतोषणां त्रिवेदमारभूषणां
सुधार्मिकोपकारिणी सुरेन्द्रवैरिघातिनीं शुभां पुष्पमालिनीं सुवर्णकल्पशाखिनीं तमोन्धकारयामिनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनज्जयोग्रकारिकां शुशुद्धकालकन्दला सुबृड्बृन्दमज्जुलां प्रजायिनी प्रजावती नमामि मातरं सतीं स्वकर्मकारणे गतिं हरिप्रया च पार्वतीम् अनन्तशक्तिकान्तिदां यशोऽर्थभुक्तिमुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां जयेश्वरी त्रिलोचने प्रसीद देवि पाहि माम् ऐं बीजालिङ्का देवी पदयुग्मधरा परा हृदयं पातु सा देवी कार्तिकेययुतां श्रीह्रीं हुं ऐं देवी परवस्या पातु सर्वदा सर्वाङ्गमे सदा पातु स्कन्दमाता पुत्रप्रदां वाणवाणामृते हुं फट् बीजसमन्वितां उत्तरस्या तथाग्ने च वारुणे नैऋतेवतु इन्द्राणी भैरवी चैव सिताङ्गी च संहारिणी सर्वदा पातु मां देवी चान्यान्यासु हि दिक्षु वै सिंहासनगता नित्यं पदमाञ्चितकरद्वयां शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता नमस्तस्यै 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 नमो नमः वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा चतुर्भुजा स्कन्दमाता यशस्विनीं धवलवर्णा विशुद्धचक्रस्थितौ पञ्चमदुर्गा त्रिनेत्राम् अभयपदमयुगमकरां दक्षिण उरुपुत्रधरां भजे पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयोरकिङ्किणी रत्नकुण्डलधारिणीं प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां चारुत्रिवलिनितम्बनीं नमामि स्कन्दमाता स्कन्दधारिणीं समग्रतत्त्वसागरं पारपारगहरां शिवा प्रभा समुज्ज्वलां स्फुपच्छशागशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तिभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दितां यथार्थनिर्मलाद्भुतां अतर्क्यरोचिरुविजां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमोचितां नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रजां सुशुद्धतत्त्वतोषणां त्रिवेदमारभूषणां सुधार्मिकोपकारिणी सुरेन्द्रवैरिघातिनीं शुभां पुष्पमालिनीं सुवर्णकल्पशाखिनीं तमोन्धकारयामिनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनज्जयोग्रकारिकां शुशुद्धकालकन्दला सुबृड्बृन्दमज्जुलां प्रजायिनी प्रजावती नमामि मातरं सतीं स्वकर्मकारणे गतिं हरिप्रया च पार्वतीम् अनन्तशक्तिकान्तिदां यशोऽर्थभुक्तिमुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां जयेश्वरी त्रिलोचने प्रसीद देवि पाहि माम् ऐं बीजालिङ्का देवी पदयुग्मधरा परा हृदयं पातु सा देवी कार्तिकेययुतां श्रीह्रीं हुं ऐं देवी परवस्या पातु सर्वदा सर्वाङ्गमे सदा पातु स्कन्दमाता पुत्रप्रदां
वाणवाणामृते हुंफट् बीजसमन्वितां उत्तरस्या तथाग्ने च वारुणे नैरृतेवतु इन्द्राणी भैरवी चैव सितांगी च संहारिणी सर्वदा पातु मां देवी चान्यान्यासु हि दिक्षु वै सिंहासनगता नित्यं पदमाञ्चितकरद्वयां शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा चतुर्भुजा स्कन्दमाता यशस्विनीं धवलवर्णा विशुद्धचक्रस्थितौ पञ्चमदुर्गा त्रिनेत्राम् अभयपदमयुगमकरां दक्षिण उरुपुत्रधरां भजे पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयोरकिङ्किणी रत्नकुण्डलधारिणीं प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां चारुत्रिवले नितम्बनीं नमामि स्कन्दमाता स्कन्दधारिणीं समग्रतत्त्वसागरं पारपारगहरां शिवा प्रभा समुज्ज्वलां स्फुपच्छशागशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तिभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दितां यथार्थनिर्मलाद्भुतां अतर्क्यरोचिरुविजां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमोचितां नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रजां सुशुद्धतत्त्वतोषणां त्रिवेदमारभूषणां सुधार्मिकोपकारिणी सुरेन्द्रवैरिघातिनीं शुभां पुष्पमालिनीं सुवर्णकल्पशाखिनीं तमोन्धकारयामिनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनज्जयोग्रकारिकां सुशुद्धकालकन्दला सुबृड्बृन्दमज्जुलां प्रजायिनी प्रजावती नमामि मातरं सतीं स्वकर्मकारणे गतिं हरिप्रया च पार्वतीं अनन्तशक्तिकान्तिदां यशोऽर्थभुक्तिमुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां जयेश्वरी त्रिलोचने प्रसीद देवि पाहि माम् ऐं बीजालिङ्का देवी पदयुग्मधरा परा हृदयं पातु सा देवी कार्तिकेययुतां श्रीह्रीं हुं ऐं देवी परवस्या पातु सर्वदा सर्वाङ्गमे सदा पातु स्कन्दमाता पुत्रप्रदां वाणवाणामृते हुं फट् बीजसमन्वितां उत्तरस्या तथाग्ने च वारुणे नैरृतेवतु इन्द्राणी भैरवी चैव सितांगी च संहारिणी सर्वदा पातु मां देवी चान्यान्यासु हि दिक्षु वै सिंहासनगता नित्यं पदमाञ्चितकरद्वयां शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा चतुर्भुजा स्कन्दमाता यशस्विनीं धवलवर्णा विशुद्धचक्रस्थितौ पञ्चमदुर्गा त्रिनेत्राम् अभयपदमयुगमकरां दक्षिण उरुपुत्रधरां भजे
पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयोरकिङ्किणी रत्नकुण्डलधारिणीं प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां चारुत्रिवलिनितम्बनीं नमामि स्कन्दमाता स्कन्दधारिणीं समग्रतत्त्वसागरं पारपारगहरां शिवा प्रभा समुज्ज्वलां स्फुपच्छशागशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तिभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दितां यथार्थनिर्मलाद्भुताम् अतर्क्यरोचिरुविजां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमोचितां नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रजां सुशुद्धतत्त्वतोषणां त्रिवेदमारभूषणां सुधार्मिकोपकारिणी सुरेन्द्रवैरिघातिनीं शुभां पुष्पमालिनीं सुवर्णकल्पशाखिनीं तमोन्धकारयामिनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनज्जयोग्रकारिकां सुशुद्धकालकन्दला सुबृड्बृन्दमज्जुलां प्रजायिनी प्रजावती नमामि मातरं सतीं स्वकर्मकारणे गतिं हरिप्रया च पार्वतीम् अनन्तशक्तिकान्तिदां यशोऽर्थभुक्तिमुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां जयेश्वरी त्रिलोचने प्रसीद देवि पाहि माम् ऐं बीजालिङ्का देवी पदयुग्मधरा परा हृदयं पातु सा देवी कार्तिकेययुतां श्रीह्रीं हुं ऐं देवी परवस्या पातु सर्वदा सर्वाङ्गमे सदा पातु स्कन्दमाता पुत्रप्रदां वाणवाणामृते हुं फट् बीजसमन्वितां उत्तरस्या तथाग्ने च वारुणे नैरृतेवतु इन्द्राणी भैरवी चैव सिताङ्गी च संहारिणी सर्वदा पातु मां देवी चान्यान्यासु हि दिक्षु वै सिंहासनगता नित्यं पदमाञ्चितकरद्वयां शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता नमस्तस्यै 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 नमो नमः वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा चतुर्भुजा स्कन्दमाता यशस्विनीं धवलवर्णा विशुद्धचक्रस्थितौ पञ्चमदुर्गा त्रिनेत्राम् अभयपदमयुगमकरां दक्षिण उरुपुत्रधरां भजे पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयोरकिङ्किणी रत्नकुण्डलधारिणीं प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां चारुत्रिवलिनितम्बनीं नमामि स्कन्दमाता स्कन्दधारिणीं समग्रतत्त्वसागरं पारपारगहरां शिवा प्रभा समुज्ज्वलां स्फुपच्छशागशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तिभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दितां यथार्थनिर्मलाद्भुताम् अतर्क्यरोचिरुविजां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमोचितां नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रजां
सुशुद्धतत्त्वतोषणां त्रिवेदमारभूषणां सुधार्मिकोपकारिणी सुरेन्द्रवैरिघातिनीं शुभां पुष्पमालिनीं सुवर्णकल्पशाखिनीं तमोन्धकारयामिनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनज्जयोग्रकारिकां सुशुद्धकालकन्दला सुबृड्बृन्दमज्जुलां प्रजायिनी प्रजावती नमामि मातरं सतीं स्वकर्मकारणे गतिं हरिप्रया च पार्वतीं अनन्तशक्तिकान्तिदां यशोऽर्थभुक्तिमुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां जयेश्वरी त्रिलोचने प्रसीद देवि पाहि माम् ऐं बीजालिङ्का देवी पदयुग्मधरा परा हृदयं पातु सा देवी कार्तिकेययुता श्रीह्रीं हुं ऐं देवी परवस्या पातु सर्वदा सर्वाङ्गमे सदा पातु स्कन्दमाता पुत्रप्रदा वाणवाणामृते हुं फट् बीजसमन्विता उत्तरस्या तथाग्ने च वारुणे नैऋतेवतु इन्द्राणी भैरवी चैव सिताङ्गे च संहारिणी सर्वदा पातु मां देवी चान्यान्यासु हि दिक्षु वै सिंहासनगता नित्यं पदमाञ्चितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता नमस्तस्यै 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 नमो नमः वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा चतुर्भुजा स्कन्दमाता यशस्विनीं धवलवर्णा विशुद्धचक्रस्थितौ पञ्चमदुर्गा त्रिनेत्राम् अभयपदमयुग्मकरां दक्षिण उरुपुत्रधरां भजे पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयोरकिङ्किणी रत्नकुण्डलधारिणीं प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां चारुत्रिवले नितम्बनीं नमामि स्कन्दमाता स्कन्दधारिणीं समग्रतत्त्वसागरं पारपारगहरां शिवा प्रभा समुज्ज्वलां स्फुपच्छशागशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तिभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दितां यथार्थनिर्मलाद्भुतां अतर्क्यरोचिरुविजां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमोचितां नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रजां सुशुद्धतत्त्वतोषणां त्रिवेदमारभूषणां सुधार्मिकोपकारिणी सुरेन्द्रवैरिघातिनीं शुभां पुष्पमालिनीं सुवर्णकल्पशाखिनीं तमोन्धकारयामिनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनज्जयोग्रकारिकां सुशुद्धकालकन्दला सुबृड्बृन्दमज्जुलां प्रजायिनी प्रजावती नमामि मातरं सतीं स्वकर्मकारणे गतिं हरिप्रया च पार्वतीं अनन्तशक्तिकान्तिदां यशोऽर्थभुक्तिमुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां जयेश्वरी त्रिलोचने प्रसीद देवि पाहि माम् ऐं बीजालिङ्का देवी पदयुग्मधरा परा हृदयं पातु सा देवी कार्तिकेययुता श्रीह्रीं हुं ऐं देवी परवस्या पातु सर्वदा सर्वाङ्गमे सदा पातु
स्कन्दमाता पुत्रप्रदां वाणवाणामृते हुंफट् बीजसमन्वितां उत्तरस्या तथाग्ने च वारुणेन ऋतेवतु इन्द्राणी भैरवी चैव सिताङ्गी च संहारिणी सर्वदा पातु मां देवी चान्यान्यासु हि दिक्षु वै सिंहासनगता नित्यं पदमाञ्चितकरद्वयां शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा चतुर्भुजा स्कन्दमाता यशस्विनीं धवलवर्णा विशुद्धचक्रस्थितौ पञ्चमदुर्गा त्रिनेत्राम् अभयपदमयुग्मकरां दक्षिण उरुपुत्रधरां भजे पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयोरकिङ्किणी रत्नकुण्डलधारिणीं प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां चारुत्रिवलिनितम्बनीं नमामि स्कन्दमाता स्कन्दधारिणीं समग्रतत्त्वसागरं पारपारगहरां शिवा प्रभा समुज्ज्वलां स्फुपच्छशागशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तिभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दितां यथार्थनिर्मलाद्भुताम् अतर्क्यरोचिरुविजां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमोचितां नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रजां सुशुद्धतत्त्वतोषणां त्रिवेदमारभूषणां सुधार्मिकोपकारिणी सुरेन्द्रवैरिघातिनीं शुभां पुष्पमालिनीं सुवर्णकल्पशाखिनीं तमोन्धकारयामिनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनज्जयोग्रकारिकां सुशुद्धकालकन्दला सुबृड्बृन्दमज्जुलां प्रजायिनी प्रजावती नमामि मातरं सतीं स्वकर्मकारणे गतिं हरिप्रया च पार्वतीं अनन्तशक्तिकान्तिदां यशोऽर्थभुक्तिमुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां जयेश्वरी त्रिलोचने प्रसीद देवि पाहि माम् ऐं बीजालिङ्का देवी पदयुग्मधरा परां हृदयं पातु सा देवी कार्तिकेययुतां श्रीह्रीं हुं ऐं देवी परवस्या पातु सर्वदा सर्वाङ्गमे सदा पातु स्कन्दमाता पुत्रप्रदां वाणवाणामृते हुं फट् बीजसमन्वितां उत्तरस्या तथाग्ने च वारुणेन ऋतेवतु इन्द्राणी भैरवी चैव सिताङ्गी च संहारिणी सर्वदा पातु मां देवी चान्यान्यासु हि दिक्षु वै सिंहासनगता नित्यं पदमाञ्चितकरद्वयां शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा चतुर्भुजा स्कन्दमाता यशस्विनीं धवलवर्णा विशुद्धचक्रस्थितौ पञ्चमदुर्गा त्रिनेत्राम् अभयपदमयुग्मकरां
दक्षिण उरुपुत्रधरां भजे पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलधारिणीं प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां चारुत्रिवलिनितम्बनीं नमामि स्कन्दमाता स्कन्दधारिणीं समग्रतत्त्वसागरं पारपारगहरां शिवा प्रभा समुज्ज्वलां स्फुपच्छशागशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तिभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दितां यथार्थनिर्मलाद्भुतां अतर्क्यरोचिरुविजां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमोचितां नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रजां सुशुद्धतत्त्वतोषणां त्रिवेदमारभूषणां सुधार्मिकोपकारिणी सुरेन्द्रवैरिघातिनीं शुभां पुष्पमालिनीं सुवर्णकल्पशाखिनीं तमोन्धकारयामिनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनज्जयोग्रकारिकां सुशुद्धकालकन्दला सुबृड्बृन्दमज्जुलां प्रजायिनी प्रजावती नमामि मातरं सतीं स्वकर्मकारणे गतिं हरिप्रया च पार्वतीं अनन्तशक्तिकान्तिदां यशोऽर्थभुक्तिमुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां जयेश्वरी त्रिलोचने प्रसीद देवि पाहि माम् ऐं बीजालिङ्का देवी पदयुग्मधरा परा हृदयं पातु सा देवी कार्तिकेययुतां श्रीह्रीं हुं ऐं देवी परवस्या पातु सर्वदा सर्वाङ्गमे सदा पातु स्कन्दमाता पुत्रप्रदां वाणवाणामृते हुं फट् बीजसमन्वितां उत्तरस्या तथाग्ने च वारुणे नैरृतेवतु इन्द्राणी भैरवी चैव सिताङ्गे च संहारिणी सर्वदा पातु मां देवी चान्यान्यासु हि दिक्षु वै सिंहासनगता नित्यं पदमाञ्चितकरद्वयां शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता नमस्तस्यै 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 नमो नमः वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा चतुर्भुजा स्कन्दमाता यशस्विनीं धवलवर्णा विशुद्धचक्रस्थितौ पञ्चमदुर्गा त्रिनेत्राम् अभयपदमयुग्मकरां दक्षिण उरुपुत्रधरां भजे पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलधारिणीं प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां चारुत्रिवलिनितम्बनीं नमामि स्कन्दमाता स्कन्दधारिणीं समग्रतत्त्वसागरं पारपारगहरां शिवा प्रभा समुज्ज्वलां स्फुपच्छशागशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तिभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दितां यथार्थनिर्मलाद्भुतां अतर्क्यरोचिरुविजां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमोचितां
नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रजां सुशुद्धतत्त्वतोषणां त्रिवेदमारभूषणां सुधार्मिकोपकारिणी सुरेन्द्रवैरिघातिनीं शुभां पुष्पमालिनीं सुवर्णकल्पशाखिनीं तमोन्धकारयामिनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनज्जयोग्रकारिकां सुशुद्धकालकन्दला सुबृड्बृन्दमज्जुलां प्रजायिनी प्रजावती नमामि मातरं सतीं स्वकर्मकारणे गतिं हरिप्रया च पार्वतीम् अनन्तशक्तिकान्तिदां यशोऽर्थभुक्तिमुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां जयेश्वरी त्रिलोचने प्रसीद देवि पाहि माम् ऐं बीजालिङ्का देवी पदयुग्मधरा परा हृदयं पातु सा देवी कार्तिकेययुतां श्रीह्रीं हुं ऐं देवी परवस्या पातु सर्वदा सर्वांग मे सदा पातु स्कंदमाता पुत्रप्रदा वाणवाणामृते हुं फट् बीजसमन्विता उत्तरस्या तथाग्ने च वारुणे नैऋतेवतु इन्द्राणी भैरवी चैव सितांगी च संहारिणी सर्वदा पातु मां देवी चान्यान्यासु हि दिक्षु वै सिंहासनगता नित्यं पदमाञ्चितकरद्वयां शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता नमस्तस्यै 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 नमो नमः वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा चतुर्भुजा स्कन्दमाता यशस्विनीं धवलवर्णा विशुद्धचक्रस्थितौ पञ्चमदुर्गा त्रिनेत्रां अभयपदमयुग्मकरां दक्षिण उरुपुत्रधरां भजे पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयोरकिङ्किणि रत्नकुण्डलधारिणीं प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां चारुत्रिवलिनितम्बनीं नमामि स्कन्दमाता स्कन्दधारिणीं समग्रतत्त्वसागरं पारपारगहरां शिवा प्रभा समुज्ज्वलां स्फुपच्छशागशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तिभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दितां यथार्थनिर्मलाद्भुतां अतर्क्यरोचिरुविजां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमोचितां नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रजां सुशुद्धतत्त्वतोषणां त्रिवेदमारभूषणां सुधार्मिकोपकारिणी सुरेन्द्रवैरिघातिनीं शुभां पुष्पमालिनीं सुवर्णकल्पशाखिनीं तमोन्धकारयामिनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनज्जयोग्रकारिकां सुशुद्धकालकन्दला सुबृड्बृन्दमज्जुलां प्रजायिनी प्रजावती नमामि मातरं सतीं स्वकर्मकारणे गतिं हरिप्रया च पार्वतीम् अनन्तशक्तिकान्तिदां यशोऽर्थभुक्तिमुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां जयेश्वरी त्रिलोचने प्रसीद देवि पाहि माम् ऐं बीजालिङ्का देवी पदयुग्मधरा परा हृदयं पातु सा देवी कार्तिकेययुतां श्रीह्रीं हुं ऐं देवी
परवस्या पातु सर्वदा सर्वांगमे सदा पातु स्कंदमाता पुत्रप्रदा वाणवाणामृते हुं फट् बीजसमन्विता उत्तरस्या तथाग्ने च वारुणे नैऋतेवतु इंद्राणी भैरवी चैवा सितांगी च संहारिणी सर्वदा पातु मां देवी चान्यान्यासु हि दिक्षु वै सिंहासनगता नित्यं पदमाञ्चितकरद्वया शुभदास्तु सदा देवी स्कंदमाता यशस्विनी या देवी सर्वभूतेषु मा स्कंदमाता रूपेण संस्थिता नमस्तस्यै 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 नमो नमः वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा चतुर्भुजा स्कंदमाता यशस्विनीं धवलवर्णा विशुद्धचक्रस्थितो पंचमदुर्गा त्रिनेत्राम् अभयपदमयुग्मकरां दक्षिण उरुपुत्रधरां भजे पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयोरकिङ्किणी रत्नकुण्डलधारिणीं प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां चारुत्रिवले नितम्बनीं नमामि स्कंदमाता स्कंदधारिणीं समग्रतत्त्वसागरं पारपारगहरां शिवा प्रभा समुज्ज्वलां स्फुपच्छशागशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तिभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दितां यथार्थनिर्मलाद्भुतां अतर्क्यरोचिरुविजां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमोचितां नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रजां सुशुद्धतत्त्वतोषणां त्रिवेदमारभूषणां सुधार्मिकोपकारिणी सुरेन्द्रवैरिघातिनीं शुभां पुष्पमालिनीं सुवर्णकल्पशाखिनीं तमोन्धकारयामिनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनज्जयोग्रकारिकां सुशुद्धकालकन्दला सुबृड्बृन्दमज्जुलां प्रजायिनी प्रजावती नमामि मातरं सतीं स्वकर्मकारणे गतिं हरिप्रया च पार्वतीं अनन्तशक्तिकान्तिदां यशोर्थभुक्तिमुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां जयेश्वरी त्रिलोचने प्रसीद देवि पाहि माम् ऐं बीजालिङ्का देवी पदयुग्मधरा परा हृदयं पातु सा देवी कार्तिकेययुता श्रीह्रीं हुं ऐं देवी परवस्या पातु सर्वदा सर्वांगमे सदा पातु स्कंदमाता पुत्रप्रदा वाणवाणामृते हुं फट् बीजसमन्विता उत्तरस्या तथाग्ने च वारुणे नैऋतेवतु इंद्राणी भैरवी चैवा सितांगी च संहारिणी सर्वदा पातु मां देवी चान्यान्यासु हि दिक्षु वै।